दशकं 95 ध्यानयोगम् आदौ हैरण्यगर्भिं तनुमविकलजीवात्मिकामास्तिदस्त्वं जीवत्वं प्राप्याय गुणगणगणितो वर्तते विश्वयोने तत्रोत्वृद्धेन सत्वेरदुगुणयुगलं भक्तिभावं गजेन चित्वा सत्वं जहीत्वा पुनरनुभवितो वर्तिता हे त्वमेव सत्वोन्मेषात् कदाचित् खलु विषयरते दोषबोधे विभूमन् भूयोऽप्येषु प्रवृत्तिः सदमतिरजति प्रोदते दुर्निवारां चित्तं तावद्गुणाश्च ग्रथितमिदमिदस्तानि सर्वाणि रोधुं तुर्ये त्वय्येक भक्तिः शरणमिति भवान् हंसरूपिण्यगादीत् सन्दिश्रेयांसि भूयां सवित् रुचिविदया कर्मिणां निर्मितानि शुद्धानन्दाच्च सान्दाः बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वं चादक्यादसख्ये ननुमदिततमां श्रेयसां भक्तिमेघां तद्भक्त्यानन्दतुल्य खलु विषयजुषां सम्मद केन वाक्याते तद्भक्त्या दुष्टबुद्धेः सुखमिह चरतो वेच्युता तस्य दाता सर्वासु सौख्यमय्यः सलिलकुहरगस्येवतो यैकमय्यः सोऽयं गल्विन्द्रलोकं कमलद भवनं योगसिद्धिश्च सिद्ध्या नागाक्षत्येददातां स्वयमनुभजिते मोक्षसौख्ये पनीहः तद्भक्तो वद्यमानोऽपि च विषयरसैः इन्द्रियाशान्तिहेतो भक्त्यैवाक्ष्म्यमाणे पुनरभिगनुदे दुर्बलेनाभिजय्यः सप्ताचिर्दीपिताचिर्दहरि किल यदा भूरिदारुप्रपञ्चम् तद्भक्त्योगेतनैव तदधिदुरितं दुर्मदाक्वेन्द्रियाणां चित्ताद्रीभवमुच्चैः बभुषिजपुलकं हर्षबाष्पं जहीत्वा चित्तं शुद्ध्येत्करं वा किमु बहुतपदा विद्यया वीतभक्तेः त्वद्गदास्वादसिद्धाञ्जनसततमरी मृज्यमानो यमात्मा चक्षुर्वर्तत्सूक्ष्मं भजति न तु तदा अभ्यस्तया तर्ककोड्याम् ध्यानं ते शीलयेयम् समदनुसुखबद्धासनो नासिकाग्रम्यस्ताक्ष पूरकादैः चिदभवनपदच्चित्तपद्मं तवाञ्च ऊर्ध्वं भवयित्वा रविविदुषिकिनः संविचिन्त्योपरिष्टादे तत्र सम्भावये त्वां सजलजलधर श्यामलं कोमलाङ्गम्
आनीलश्लक्षकेशम् ज्वलितमकरसत्कुण्डलम् मन्दार चन्दाद्यम् कौस्तुभश्री परिगतवनमाडोरुगाराभिरामम् श्रीवत्साङ्गम् सुभागुम् मृदुलसदुदरम् काञ्चनच्छायचेरम् चारु स्नेग्धोरुम् अम्बोरुगलितपदम् भावये सम्भवन्तो सर्वाङ्गे शृङ्गरङ्ग कुरुगमिति मुहुर् धारयन्नीशतीतम् तत्राप्येकत्रयुङ्गे वदनसरसिजे सुन्दरे मन्दहासे तत्र लीनम् सुचेदः परमसुगचिद्वैररूपे विसन्मन् अन्यन्नो चिन्तयेयम् मुहुरिति समुपारूढयोगो भवेयम् इत्थं सद्ध्यानयोगे सदि पुनरणिमा जष्टनं सिद्धयसा दूरश्रुत्यादयोऽपि खगमगमिकया संवदेयुर्मुरारे तत्सम्प्राप्तौ विलम्ब वगमखिलमिदम् नाद्रिये कामयेयम् त्वमेवानन्दपूर्णम् पवनपुरपदे पाहि माम् सर्वतापदे पवनपुरपदे पाहि माम् सर्वतापदे पवनपुरपदे पाहि माम् सर्वतापदे ॐ श्री पूर्णानन्दने नमः सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द